वेंकडनातारियनकवितार्कितकेसरी वेधांत अचारिय वर्योमे सन्नि दध्धाम सदाकुति श्री लक्ष्मी शहस्रम लक्ष्मी शरन लाक्षा लक्षितवक्षसे वक्षसे विष्वसर्गाति लेलाय नमः இந்த காரண்ய ஸ்தபகம் தேவியின் கருணா வைபவத்தை பற்றி பேசுகின்றது எம்பெருமானின் காரண்யத்தின் வடிவமே பெரிய பிராட்டி நம்முடைய சம்பிரதாயத்தின் படி எம்பெருமானின் கருணையே பெரிய பிராட்டியும் பொறுமையே பூவி தேவியும் ஆகும் சுவாமி தேசிகன் கருணாம் இவ என்றே அவளை குறிப்பிடுகின்றார் எம்பெருமானின் கல்யாண குணங்களான வீரிய சக்தி தேஜஸ் ஆகிய ஆறு குணங்களும் பிராட்டியின் தயாவிடில் நிறைவடைவதில்லை இந்தரனை காத்தமை ராட்சசிகளை அனுமானிடமிருந்து காத்தமை முதலிய பிரசித்தி பெற்ற வைபவங்களின் மூலம் தாயாரின் காரண்ய வைபவத்தை அழகாக விளக்குகிறார்

धननि जीवयितुम् जगत् अर्पितम् दशमुखप्रमुखैर्दृदशारिभिः जनकयज्ञमही झटरे झनिम् कृतवती भवती कृपयारमे। रमे अकरुणा करुणा ध्रुवम् अम्बते क्षितितले भवतीम् अवतार्यया அஹஹயாது புரஸ்திதி வேதனாம் அயமயாத் ஜகதார்த்தி நிவ்ருத்தயே இதுல இரண்டாவது வரியில சில பாட புத்தகங்கள் அவதீர்யா அப்படின்னும் கடைசி வரியில அகமயத் அப்படிங்கிறதுக்கு பதிலா அயம் அதார் ஜகதார்த்தி நிவத்தையே அப்படிங்கிற பாடபேதமும் வருது அவ குருவின் மூலமா கத்துக்கும் பொழுது எது உகந்ததா இருக்கோ

वायसम्प्रति न वायसक्रमम् देवि जानकि दयारसात्वया पादयो जनकृता द्रवीकृतम् अब्धेर्कन्ये जननि महताम् आगसाम् जन्म गेहेषु अस्मादृक्षे अपि च ी ध्रुवं त्वम् साक्षी तस्मिन् युतिदश सारसाक्षी व्यपेते या तु स्त्रीणां कभलनविधिं याच रामस्तिष्टतो रामस्तिष्ठतु नाम यो न विमृते निर्हेतुकम् सुग्रीवैकविरोधिनं क्षितिसुते संहृत्य तम्बालिनम् कारुण्याम्बुनितिस्त्वमेव नियतम् त्युप्तात्मपीठं यतः रक्षस्त्रीनिकरं ररक्षिततमप्यात्राकसम् ரெண்டு இடத்துல ஒரு பாடபேதம் வரும் முதல் நாம யோன விதய அப்படிங்கிற பாடபேதம் வருது அதே மாதிரி மூணாவது காருண்யாம்பு நிதி துவமேவ நியத்தம் கிளிப்தாத்ம பீடம் அப்படிங்கறதும் அதே இடத்துல கிளிப்தாத்ம பீடத்துக்கு பதிலா கிளிப்தாத்ர பீடம் அப்படிங்கறது பாடபேதமா வருது குருணா பிளவீன கருணாத்மனா வினா ஹரிநாங்கசோதரி குணாம் உதே தவ ஜனனாதி ரோக மரணாதி வேதனா வருணாலயஸ்ய தரணாய கா वैवायतति कृपारघुपतेर्देवस्य सत्यं यतो वैदेही त्वतसन्निधौ भगवता निरागा हतः निन्ये कापि वदूर्वतम् तव तु सान्निध्ये त्वदङ्गव्यधाम् कुर्पानोऽप्यभितपदन्न शरण काको विवेगोच्चितः चकित चकितसमुदञ्झन् निशिचर प्रपञ्च प्रक्षिप्त पवन सुत कुतवह यतो जातः शीतस्तमिह भव सन्तापविवशे कृपापूरम् उष्णांशुवंशम् गतवति विबुध द्वेषि सोषाय ये रोषात् एष्यत्तत्योषिधाघ शतमपि कृपया क्षन्तुकामैव नूनम् धत्ते कन्या जनन्या गुणमिति निपुणं किं वदन्तीं विधन्ती पूर्वं सर्वं सहायम् उदयमकुरुता भोगिशैलेन्द्रकान्ते अवितुमिह दया ते देवि मार्गत्यशक्ति अहम् अपि शरणार्थी हन्त मज्जन्भवाब्धौ घटनम् उचितम् आसीत् आवयोर्ध्वयोगात् कलशजलधिकन्ये हातुम् एनं न युक्तम् कार्येषु कारणगुणानि यतं भवन्तीति उक्तिं सदाम् अविदताम् अवधारयामः चान्त्रिकला च भवति च पयोतिमद्यात् जाते यथम्बसुदया दयया च शीते आसादितोन्नतपदेषु गिरीशमुख्येषु आरोढुमब्जनिलये शिथिलाभिलाषा नीचे तु मादृशितया रसनिम्नघाते प्राप्ताधरा प्रवहतीत्यनुरूपम् एतत् शौरिश्चकास्ति हृदयेषु शरीरभाजाम् तस्यापि ते विहृदयम् त्वम् अनुप्रविष्टा पद्मे तवापि हृदये प्रथिता धामे भजाकृतखिलातिशयां शयामः शयाम नित्यं विश्वं वशयति हरित् निग्रहानुग्रहाभ्याम् आध्ये शक्तिं विघटयति ते हन्तकारुण्यपूरः ईषन्न्यूनं तदिहदयितात् ईशिधृत्वं भवत्याः तत् शेषत्वं कथमितरथा देवि तुल्येऽपि भुम्नि विहितं जगतं विवेकहाडात् अहितं कर्म च अपयात अपयातगुणं हरि कृपया केवलयैव पालये क्षणमभ्यनवस्थितौ जनागः क्षमिता न क्षमितेति सानुकम्पा अवतारदशासुधेविरूपैः अनुरूपैरनुगाकसि मुकुन्तम् लतिकलितायासे श्वासे घलिते घले भ्रमति नयने भ्रान्ते स्वान्ते इयाशुशुक्षासुषो त्वरयतिथया झन्तोर्हन्तो क्रमे भवती्रमे त्वमपि कृपणत्राणि प्राणेश्वरं च पराङ्मुकम् काक्रान्तं भव जलनिधिं दुस्तरं योगिभर्यैः पापा नाम्नस्तरितुमधुना काकदालोकधात्रे एवं यद्युदयमतिमतिस्तावकीम् अधिकन्ये धन्ये दृष्ट्वा ततपि करुणां धैर्यमेत्यन्तरात्मा तपोभिरिहयोगिनस्तव दयम् अविन्दन्तयाम् अकिञ्चनतया पिताम् अमृतसोद्धरी प्राप्नुमः समाधिपटवश्रमात् अनुभवन्ति यद्धैव तम् तदेव यमुनाततीतरुगणः सुखेनान्वभूत् अपार परितापकृत् भवत पात पान्धावयम् प्रपामिव शुभावनीम् तव कृपामुपासीमहि उदञ्चित धनञ्जय प्रभुर्बुधार हेतिर्यया यया

अनुकम्पाम् नाम नाभम् अवलम्बे इति श्रीमद् वेङ्कटाध्वरि विरचिते श्रीमत् लक्ष्मी सहस्रे कारुण्यस्तबकश्चतुर्थः सम्पूर्णम् शुभमस्तु कवितार्किकसिंहाय कल्याण गुणशालिने श्रीमते बिंकटेशाये विधान तक नमः